महाभारते भीष्मपर्वान्तर्गते अष्टादशाध्यायेषु विभक्ता सप्तशतश्लोकपरिमिता परिज्ञानसूर्यराशिः विद्यते, या श्रीभगवद्गीता नाम्ना प्रसिद्धिं गता। पुण्यक्षेत्रे कुरुक्षेत्रे युद्धाय सज्जीभूय समुपस्थितयोः कौरवपाण्डवसेनयोर्मध्ये किंकर्तव्यविमूढस्य कर्तव्यपथभ्रान्तस्य मोहाकुलित अन्तःकरणस्य अर्जुनस्य ज्ञानप्रकाशेन मोहान्धकारं निरस्य सन्मार्गप्रवृत्तये वेदानाम् उपनिषदानां सारभागं साक्षात् भगवतः उपदिष्टम्। इदं परमात्मसाधकं गीताज्ञानामृतं। गीता न केवलम् उपनिषदाम् एवं अपितु समग्रस्यापि पूर्ववर्तिनो वाङ्मयस्य सारम् उपस्थापयति। अतएव गीता लोकप्रिया विश्वप्रिया च अभवत्। उक्तं च सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। गीतायाः जीवनदर्शनं जीवनविज्ञानम् अद्भुतं सर्वश्रेष्ठञ्च। गीतायाः सर्वविषयावगाहित्वेन ज्ञानविज्ञानसमन्वयात् आध्यात्मविद्याचरमोत्कर्षेण जगतो विनश्वरताप्रतिपादनेन साधनापद्धतिः प्रवृत्त्या आचारविचारशिक्षया कर्तव्याकर्तव्यप्रबोधेन निष्कामकर्मदीक्षया अनासक्तियोगशिक्षया च सर्वश्रेष्ठम्। एवं सकलशास्त्राणां सारभूता नवनीतकल्पा रससुखदा कर्तव्यपथप्रदर्शिका सर्वशास्त्रमयी गीता सर्वाणि शास्त्राणि अतिशेते। अतः एवोक्तं गीतासु गीता कर्तव्या किमन्ये शास्त्रविस्तरे या स्वयं पद्मनाभस्य मुखपद्माद्विनिश्रिता। गीतायाः मूलमन्त्रम् अस्ति यत् कर्तव्यकर्म एव मानवस्य अधीनमस्ति। अतः फलस्य अभिलाषा कदापि न कर्तव्या। अनासक्तभावेनैव कार्यकरणं गीतायाः परमोपदेशः। तदुच्यते कर्मण्येवाधिकारस्थे मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि। गीतायाः जीवनविज्ञानम् अद्भुतम् अभूतपूर्वं च। स्वकर्तव्यपालनं मानवस्य परमं कर्तव्यं। कर्तव्यपालनेनैव जीवनस्य साफल्यं सिद्धिलाभश्च। स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः। कर्मफलस्य अवश्यं भावित्वम् उपादेयता। साधुनिरूप्यते यत् न हि कर्मनाशः न च कर्मफले प्रत्यवायः। स्वल्पमपि सुकृतं महद्भयविनाशकं। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। स्वधर्मानुशिष्टं कर्म कथमपि न परिहेयं। स्वधर्मे निधनमपि श्रेयोवहम्। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। कर्तव्यस्य कर्मणः अनिवार्यत्वम् उपादेयता उपस्थाप्यते यत् स्वकर्तव्यानुष्ठानम् अन्तरेण लोकयात्रापि न प्रवर्तते। नियतं कुरु कर्मत्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि च तेन प्रसिद्धेद कर्मणः। अनासक्तिभावनया क्रियमाणं कर्म न बन्धनहेतुः न च विषयोपलेपसाधनम् अपितु दुःखपापविनाशनत्वाद् योगरूपं सत् त्रिविधतापापहं संजायते। उच्यते च बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम्। प्राचीनकालेऽपि जनकादयः यतयः मुनयः कर्मणा एव अनासक्तिधियश्च स्वजीवने साफल्यं सुतरां लभिरे। गीतायाः ज्ञानं सार्वभौमम् अस्ति। एतस्याः उपदेशं न केवलं विशिष्टसम्प्रदायानां कृते अपितु सर्वेषां मानवानां कृते अत्युत्कृष्टम्। भगवद्गीता जीवनस्य समाधानम् अस्ति। गीतायाः ज्ञान कर्म भक्तेः वर्णनं वर्तते। मानवानाम् उद्धाराय तेषां रुचि योग्यता श्रद्धानुसारं कर्मयोग ज्ञानयोग भक्तियोगश्चेति साधनत्रयं प्रतिपादितम्।
एतेषु एकस्यापि कृताश्रयः मानवः स्वकीयम् उद्धारं कर्तुं समर्थः भवति। एवं गीतायाः जीवनविज्ञानं मोहं नाशयति, शुद्धां स्मृतिम् अभिगमयति। भगवत उपदेशं श्रुत्वा विगतशङ्कः स्मृतिर्प्राप्ति अर्जुनः निश्चयेन कथयति यत् मम मोहः नष्टः। गतसन्देहो अहं त्ववचनम् अनुसृत्य कार्यं करिष्यामि। नष्टो मोहः स्मृतिर्लब्ध्वा त्वत्प्रसादान्मयाच्युत। कीर्तिरक्षा मानवस्य मुख्यं लक्ष्यम्। अयशो दूषितस्य नरस्य जीवनेन अलम्। यशो हि परमं भूषणम्। संभावितस्य च कीर्तिर्मरणादिति रिच्यते। यदि केवलं भगवद्गीता एव धीयते, विविच्यते, चिन्तयते, लौकिकजीवने व्यवह्रियते च तर्हि मानवजीवनं सर्वथा सुखशान्तिसमन्वितं भविष्यति। अत्र न संशयः। अत्र जीवनस्य जीवनादर्शं पदे पदे दृश्यते। निखिलेऽपि संसारे आत्मज्ञानेन तुल्यपावनं शुद्धिकरं पापनाशकं कोऽपि न वर्तते। ज्ञानप्राप्त्यर्थं श्रद्धयाः परमावश्यकता विद्यते। तथा हि उक्तं श्रद्धावान् लभते ज्ञानम्। ज्ञानेनैव मोक्षद्वाराणि उद्घाटितानि भवन्ति। यदा मानवः स्वमनसि विद्यमानानां गतिशीलकामनानां परित्यागं करोति, यदा च सः स्वात्मनि एव सन्तुष्टः भवति, तथैव स स्थितप्रज्ञः भवति। गीताशान्ते अन्यदपि मार्गं सूचयति। यः मनुजः सर्वान् कामान् विहाय निःस्पृहः ममत्वविरहितः अहङ्कारविवर्जितः च आचरणं करोति, सः शान्तिं प्राप्नोति। यदा वयम् अहङ्कारः ममत्वस्पृहा च त्यजामः, तदा स्वयमेव कामनाः तिरो भवन्ति। यत्र कामनायाः अभावः तत्र शान्तेः प्रवेशः भवत्येव। स्थितप्रज्ञस्य एषा स्थितिः ब्रह्मस्थितिः अस्ति। एवं स्थितिप्रज्ञतां विना मोहविनाशः न सम्भवति। केचन दार्शनिकाः भावा ये दर्शनानां सारभूता आदर्शरूपाश्च सन्ति, ते तथा रुचिरया भाषाभिहिता सन्ति यथा सर्वजनग्राह्यत्वं भजन्ते। यथा आत्मनः अजरत्वम्, अमरत्वम्, अविनाशित्वं च यद् दर्शनानां सारमस्ति, तत् कथमपि हृद्यरूपेण माधुर्येण च प्रस्तूयते। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। आत्मनः अवध्यत्वं शाश्वतत्वं चोपदिशता प्रोच्यते। नैनं छिन्दन्ति शस्त्राणि, नैनं दहति पावकः, न चैनं क्लेदयन्त्यापो, न शोषयति मारुतः। मृत्युना शरीरनाशो न तु आत्मविनाशः। अन्यजन्मधारणं जीर्णवस्त्रपरिवर्तनेन नववस्त्रधारणमिव विज्ञेयं। तद्यथा वाशांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि, तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। विषयाशक्ते पुरुदर्कत्वं दुष्परिणामित्वं च कथमिव मनोवैज्ञानिक्या शैल्या प्रतिपाद्यते। यद् ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते, सङ्गात् सञ्जायते कामः, कामात् क्रोधोऽभिजायते, क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। इन्द्रियसंयमः साफल्यस्य साधनमिति। अत एवोच्यते यत् संयमिनः एव प्रज्ञा प्रतिष्ठिता भवति। तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। ज्ञानस्य परमपावनत्वं, सर्वकर्मनाशकत्वं, सर्वदुःखनिवारकत्वं च प्रतिपाद्यते। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते, तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। जीवने श्रद्धाया किं महत्त्वं, किं च तदुपयोगित्वम् इति निरूपयता प्रोच्यते। श्रद्धावान् लभते ज्ञानं, तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति।
युक्ताहार विहार एव योग साधने सक्षमः तादृश्यैव आत्यान्तिकी दुःखप्रहाणि संजायते। युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। दैवी संपत् आसुरी संपदश्च वर्णनम् आचारशास्त्रं मानवजीवनस्य कर्तव्याकर्तव्यं च प्रस्तौतितराम्। अहिंसादिगुणगण संपृक्ता दैवी संपत् विमोक्षाय हिंसा मिथ्याभाषणादि दुर्गुणगणेषु निरता आसुरी संपत् बन्धनाय विनाशाय च प्रवर्तेते नात्र संशयः। दैवी संपत् विमोक्षाय निबन्धायासुरी मता। एवमिह गीता प्रतिपादितानां केषाञ्चित् सिद्धान्तानां समासतो अत्र वर्णनम् उपस्थापितम्। एतस्यावलोकनेन निश्चप्रचम् एतत् सिद्ध्यति यद् गीतायाः सर्वेषां दर्शनानाम् उपनिषदानां च सारः प्रस्तूयते। यदि केवलं गीतैका एव अधीयते विविच्यते चिन्तयते लौकिकजीवने व्यवह्रियते च तर्हि मानवजीवनं सर्वथा सुखशान्ति समन्वितम् उच्चादर्शयुक्तं च भविष्यति। अतः साधुच्यते गीतासु गीता कर्तव्या किमन्ये शास्त्रविस्तरे या स्वयं पद्मनाभस्य मुखपद्माद् विनिश्रिता।